प्रकाशानाम् अनन्तरम् अनुपप्लुतचेतसाम् आविर्भूतप्रकाशानां येषां ऋषीणाम् अतीत अनागत ज्ञानम् तत्र कीदृशं ज्ञानम् अतीत अनागत ज्ञानम् इत्युक्ते अतीत ज्ञानम् इत्युक्ते भूतकाल विषयकं ज्ञानम् अनागतम् इत्युक्ते भविष्यत्काल विषयकं ज्ञानम् तदेव अतीत अनागत ज्ञानम् इति अतीत अनागत ज्ञानम् इत्युक्ते तत्र तर्हि पुनरेकवारं पश्यामः आविर्भूत प्रकाशानां तर्हि निरावरणख्यातीनां योगीनां यत् अतीत अनागत ज्ञानं जायते अतीत अनागत ज्ञानम् इति पुनरेकवारम् अतीत ज्ञानम् इत्युक्ते भूतकाल ज्ञानम् अनागत ज्ञानम् इत्युक्ते भविष्यत्काल ज्ञानम् इत्युक्ते त्रिकाल ज्ञानिनः एते त्रिकालदर्शिनः एते ऋषयः किमर्थम् इत्युक्ते तेषां ज्ञानस्य आवरणं निर्गतमस्ति अज्ञानस्य अज्ञानरूप आवरणं निर्गतमस्ति अज्ञानरूप आवरणं यदा निर्गतं भवति भवन्तः भूतमपि द्रष्टुं शक्नोति भविष्यदपि द्रष्टुं शक्नोति तर्हि तादृश ऋषयः तेषां कीदृशं ज्ञानम् अतीत अनागत ज्ञानं प्रत्यक्षं तु वक्तव्यं नास्ति तत्तु अस्ति एव अतीत ज्ञानम् अनागत ज्ञानं च प्रत्यक्षात् तेषाम् अतीत अनागत ज्ञानं भवति तत् तत् प्रत्यक्षात् न विशिष्यते तद् ज्ञानं तेषां तादृशं ज्ञानमस्ति खलु तद् प्रत्यक्षात् प्रत्यक्षं यद् वयं द्रष्टुं पश्यामः प्रत्यक्षं यत्किमपि ज्ञानं प्राप्नुमः ततः भिन्नं नास्ति इत्यर्थः इत्युक्ते तेषां तत् ज्ञानं प्रत्यक्षतुल्यमस्ति इत्यर्थः अर्थात् आगम तेषां ऋषीणां तत् ज्ञानं भवति खलु तत् ज्ञानं कीदृशं भवति आर्ष आगमः सः तद् आर्षं ज्ञानमस्ति तत् ज्ञानं प्रत्यक्षमिव प्रत्यक्षात् न विशिष्यते इत्युक्ते प्रत्यक्षापेक्षया अन्यत् किमपि नास्ति तत् प्रत्यक्षः एव इत्यर्थः तर्हि तत्र कथमस्ति यदा वयं स्वच्छे दर्पणे वयम् अस्माकं मुखं द्रष्टुं शक्नुमः सम्यक् स्वच्छं दर्पणं स्वच्छदर्पणे वयं पश्यामः चेत् अस्माकं मुखं स्पष्टं तत्र द्रष्टुं शक्यते एवमेव ऋषीणां तपसा विशुद्धे अंतःकरणे किं भवति अस्मदादिभिः यद् अग्राह्यम् अस्माभिः यत् द्रष्टुं वयं न शक्नुमः अस्मदादिभिः अग्राह्यम् अपि वस्तु तेषां पुरतः तेषाम् अंतःकरणे तत् ते द्रष्टुं शक्नुवन्ति तद् वयं द्रष्टुं न शक्नुमः किमर्थम् अस्माकम् आवरणमस्ति रजस्तमो गुणम् अभिभूतम् अस्ति अस्माकं चित्तं तेन कारणेन अस्माकं प्रकाशः आविर्भूतः नास्ति तेन कारणेन अस्माकम् अतीतं वा अनागतं ज्ञानं वा न भवति ऋषीणाम् अंतःकरणे यदा दर्पणे यदा चित्रं पश्यति प्रतिबिम्बं दृश्यते तद्वत् तपसा निष्कल्मषे तेषाम् अंतःकरणे तत् पूर्णं द्रष्टुं शक्नोति तर्हि तत् प्रत्यक्षात् भिन्नं नास्ति तत् प्रत्यक्षमेव तेषां कृते तत् प्रत्यक्षमेव तर्हि भवन्तः एतद् वक्तुं न शक्नुवन्ति अरे अरे तत् प्रत्यक्षं नास्ति इति तत् प्रत्यक्षमेव अस्ति इति तेषां यत् ज्ञानं तदेव प्रत्यक्षात् न विशिष्यते इति उक्तम् अर्थात् प्रत्यक्षं ज्ञानमेव अस्ति तत् संशयरहितरूपेण वयं वक्तुं शक्नुमः अर्थात् तेषां प्रत्यक्षरूपेणैव तेषां ज्ञानं स्वीकरणीयम् इति आशयः तावदेव तत्र वक्तव्यमस्ति तर्हि तत्र उक्तवान् आगमज्ञानस्य वैशिष्ट्यं महत्त्वं प्रतिपादयति इति प्रथमकारिका अत्र समाप्ता पठित्वा वयम् अग्रे गच्छामः अन्वयः तु स्पष्टः जातः अनुपप्लुतचेतसां
आविर्भूत प्रकाशानां येषां ऋषीणाम् अतीत अनागत ज्ञानं भवति तत् प्रत्यक्षात् न विशिष्यते इति अन्वयः। इति तस्य अन्वयः। अग्रे गच्छामः, एकवारं पठित्वा अग्रे गच्छामः। आविर्भूत प्रकाशानाम् आविर्भूतप्रकाशानाम् अनुपप्लुतचेतसाम् अनुपप्लुतचेतसाम् अतीतानागतज्ञानम् अतीतानागतज्ञानम् प्रत्यक्षान्न विशिष्यते। प्रत्यक्षान्न विशिष्यते। अग्रिमा कारिका अतीन्द्रियानसंवेद्यान् अतीन्द्रियानसंवेद्याम् पश्यन्त्यार्षेण चक्षुषा पश्यन्त्यार्षेण चक्षुषा ये भावान् वचनं तेषाम् ये भावान् वचनं तेषाम् नानुमानेन बाध्यते। नानुमानेन बाध्यते। पुनरपि एकवारम् अतीन्द्रियानसंवेद्यान् अतीन्द्रियानसंवेद्यान् पश्यन्त्यार्षेण चक्षुषा पश्यन्त्यार्षेण चक्षुषा ये भावान् वचनं तेषाम् ये भावान् वचनं तेषाम् नानुमानेन बाध्यते। नानुमानेन बाध्यते। अत्र एवमस्ति, इन्द्रियार्थसम्बन्धः, इन्द्रियार्थसन्निकर्षजं ज्ञानम्, इन्द्रियार्थसन्निकर्षजन्यं ज्ञानं प्रत्यक्षम् इति अस्ति। नैयायिकानां मतं तत्। प्रत्यक्षप्रमाणस्य लक्षणं नाम इन्द्रिय अर्थ सन्निकर्षः सम्बन्धः। इन्द्रिय अर्थ सन्निकर्षः नास्ति यत्र तद् प्रत्यक्षं नास्ति, तत्तु भ्रमः भवति, भ्रमज्ञानमिति वक्तव्यं भवति। यत्र इन्द्रिय सम्बन्ध विषयकत्वं नास्ति तद् ज्ञानं भ्रमज्ञानमित्युच्यते। यदा कथमित्युक्ते रज्जुसर्पज्ञानमिव, शुक्तिरजतज्ञानमिव, शुक्तिं दृष्ट्वा रजतमिव भासते। शुक्ति नाम तद् भवति खलु, समुद्रतीरे यत् पतति शुक्ति इत्युच्यते तस्य। शेल्, शेल् इति इंग्लिश भाषायां वदति शेल्। शुक्तिं दृष्ट्वा रजतमिव ज्ञानं भवति भ्रमः। रज्जुं दृष्ट्वा सर्प इव ज्ञानं भवति। तद् वस्तुतः यथार्थ ज्ञानं नास्ति, प्रत्यक्षं नास्ति, भ्रमः अस्ति। एवमेव एकपक्षः पूर्वपक्षं मनसि निधाय एवमेव अर्थात् इन्द्रियार्थसन्निकर्षः नास्ति चेत् तज्ज्ञानं भ्रमः इति। यदा रज्जोः उपरि सर्पः अथवा एवमेवं भवति। एवं ऋषीणां ज्ञानमपि मिथ्या अस्ति वा? कारणं तत्र इन्द्रियार्थसन्निकर्षः तु नास्ति, इन्द्रियार्थसन्निकर्षत्वं नास्ति तत्र। तर्हि इन्द्रियार्थसन्निकर्षत्वं नास्ति चेत् तज्ज्ञानं किं भवेत्? मिथ्या भवेत्। तर्हि एतस्य संशयस्य उत्तरं प्रतिपादयति। अर्थात् एतज्ज्ञानम् आर्षज्ञानं मिथ्या। किमर्थम्? इन्द्रियार्थसम्बन्धविषयत्वे सति प्रत्यक्षत्वात् इति अत्र अनुमानप्रमाणेन एतस्य खण्डनं भवति वा? अर्थात् किं तत्र आर्षज्ञानं मिथ्या, एक अनुमानम्। आर्षज्ञानं मिथ्या केन कारणेन, केन हेतुना? इन्द्रियार्थ
सन्निकर्षज ज्ञान इन्द्रियार्थसम्बन्ध किं वदामः इन्द्रियार्थजन्यं नास्ति तदिति कृत्वा कथं भवति आर्षं ज्ञानं मिथ्या किमर्थम् इन्द्रिय असम्बन्ध विषयकत्वे सति इति तत्र आशयः अर्थात् इन्द्रियार्थजन्यं ज्ञानं तत्र तद् वाक्यम् अत्र अस्ति भवन्तः एकवारं पठन्तु तत्र पश्यतु अहं दर्शयामि आर्षं ज्ञानं मिथ्या इंद्रिय असंबंध विषयकत्वे सति प्रत्यक्षत्वात् शुक्तिरजतत्ववत् इति अनुमानेन इति एकं वाक्यम् अस्य अतः पुनरपि एकं वाक्यम् आर्षज्ञानं मिथ्या इंद्रिय संबंध विषयकत्वे सति प्रत्यक्ष विषवाक्यद्वयम् आर्षज्ञानं मिथ्या अस्ति किमर्थं प्रत्यक्षस्य लक्षणमस्ति इंद्रिय अर्थ सन्निकर्षः अत्र इंद्रियार्थ संबंधत्वं नास्ति तेन कारणेन प्रत्यक्षं नास्ति इति अनुमानेन ऋषीणां ज्ञानस्य खण्डनं कर्तुं प्रयासः तर्हि तस्य निराकरणं करोति ये ऋषीणां ज्ञानम् आगम प्रमाणेन बाधितं न भवेत् इति एतस्याः कारिकायाः आशयः अर्थात् अनुमान प्रमाणेन भवन्तः ऋषीणां ज्ञानस्य खण्डनं कर्तुं चिन्तयति चेत् तन्न भवति अनुमान प्रमाणेन ऋषीणां ज्ञानस्य बाधा नास्ति इति प्रतिपादयितुम् एषा कारिका ऋषीणां ज्ञानम् अस्ति यत् तत् ज्ञानम् इन्द्रियार्थसन्निकर्षचं नास्ति तथापि तत् प्रत्यक्षमस्ति तद् अनुमान प्रमाणेन खण्डितुं न शक्नोति बाधितुं न शक्नोति इति आचार्यः अत्र अनया कारिकया प्रतिपादयति अतीन्द्रियान् असंवेद्यान् पश्यन्ति आर्षेण चक्षुषा ये भावान् वचनं तेषां न अनुमानेन बाध्यते इति पदच्छेदः अतीन्द्रियान् असंवेद्यान् पश्यन्ति आर्षेण चक्षुषा ये भावान् वचनं तेषां न अनुमानेन बाध्यते अति भावान् इति पदार्थान् इत्यर्थः भावान् कीदृशान् भावान् अतीन्द्रियान् असंवेद्यान् भावान् अतीन्द्रियान् इति असंवेद्यान् इति शब्दद्वयं भावान् इत्यस्य विशेषणं भावः भावः नाम पदार्थः भावान् इत्युक्ते पदार्थान् इत्यर्थः कीदृशान् पदार्थान् अतीन्द्रियान् अतीन्द्रियान् इत्युक्ते इन्द्रियम् अतिक्रान्तः इति अतीन्द्रियः इन्द्रियम् अतिक्रान्तः इति अतीन्द्रियः अतीन्द्रियाः तान् अतीन्द्रियान् अर्थात् इन्द्रियैः अग्राह्यान् इति अतीन्द्रियान् इंद्रियों से इंद्रियैः अवगन्तुं गृह्णातुं न शक्नोति इति तादृशान् भावान् इति अतीन्द्रियान् तेनैव इंद्रियैः अग्राह्यः भवति चेत् तद् असंवेद्यान् अपि भवन्ति असंवेद्यान् इति इत्युक्ते प्रत्यक्षपूर्वकैः अनुमानादिभिः अपि अग्राह्यान् इति तत्र बोधविषयान् संवेद्यं न भवति तत् संवेदनं कदा भवति यदा इन्द्रियेण अवगन्तुं शक्यते तत्रैव संवेदः भवति यदि इन्द्रियेण न भवति तस्य संवेदनं न भवति यदा भवन्तः प्रत्यक्षं नेत्राभ्यां पश्यति अथवा त्वचा स्पृशति इति सर्वत्र संवेदः भवति
संवेद्यः भवति। किमर्थं? तद् इन्द्रियसंसर्गजमस्ति। यत्र इन्द्रियार्थसन्निकर्षः नास्ति, अतीन्द्रियं भवति, तत्र संवेदः अपि न भवति। तर्हि ते भावाः संवेद्याः न, ते भावाः असंवेद्याः। तर्हि असंवेद्यान् भावान्, किमर्थम् असंवेद्यान् भावान्? ते भावाः अतीन्द्रियाः, ते भावाः अतीन्द्रियाः। तर्हि अतीन्द्रियान्, इंद्रिय अग्राह्यान्, अत एव असंवेद्यान्, तेनैव कारणेन, अत एव तदा योजनीयं तत्र अतीन्द्रियान् ब्रैकेट मध्ये देयम् अतीन्द्रियान्, अत एव असंवेद्यान्, अत एव असंवेद्यान् भावान् ऋषयः, ते तान् भावान्, किं तान् भावान् ये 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 नाम ये ऋषयः आर्षेण चक्षुषा पश्यन्ति, आर्षेण चक्षुषा पश्यन्ति। आर्षेण, आर्षेण इत्युक्ते, आर्षेण नाम व्यावहारिकाद् अन्येन। आर्षेण नाम ज्ञानं, व्यावहारिकं ज्ञानम् अस्माकम् अस्ति एव। अस्माकम् आर्षेण चक्षु, अस्माकं व्यावहारिकी चक्षु अस्ति, मांसचक्षुः, वयं यत्किमपि पश्यामः तद् भिन्नम्, एतद् भिन्नम्। आर्षेण चक्षुषा इत्युक्ते व्यावहारिकाद् अन्येन अलौकिक समाधिरूप तपोलब्धेन चक्षुषा इति एतद् वाक्यम् अत्र अस्ति। पश्यतु, अलौकिकम्, अलौकिक समाधिरूप तपोलब्धेन चक्षुषा इति। अर्थात् एतद् अलौकिकं सर्वेषां न प्राप्नोति, तद् तत्र अलौकिक समाधि रूप तपोलब्धेन, तपसा प्राप्तमस्ति एतत् चक्षु, सर्वेषां न भवति। तदेव आर्षेण चक्षुषा। आर्षेण इत्युक्ते तस्य पूर्णविवरणं पश्यतु, व्यावहारिकाद् अन्येन अलौकिक समाधिरूप तपोलब्धेन चक्षुषा। चक्षुषा इति मांसचक्षुः नास्ति, अस्माकं मांसचक्षुः, सा चक्षुः न। चक्षुसदृशेन योगज धर्मेण पश्यन्ति। तद् वस्तुतः एवं नेत्रं निमील्य न, तद् किं भवति, कथं पश्यति? पश्यतु, चक्षुसदृशेन योगज धर्मेण, आर्षेण चक्षुषा इति तदस्ति, योगजन्य धर्मेण, योग योगः योगजन्य धर्मेण ते किं पश्यन्ति? तत्सर्वं सत्यं, तत्सर्वं पश्यन्ति ते। अतीन्द्रियान् असंवेद्यान् तान् भावान् ये ऋषयः आर्षेण चक्षुषा पश्यन्ति, अतीन्द्रियान् भावान्। पुनः किमस्ति? तेषां, तेषां ऋषीणां वचनं, तथा भूतं वचनं। कीदृशं वचनम्? आर्षेण चक्षुषा अतीन्द्रियान् भावान् दृष्ट्वा तदनन्तरं तेषां यद् वचनं, तद्वचनम् अनुमानेन न बाध्यते, अनुमानेन न बाध्यते, अनुमानेन हेतुवादेन तर्केण न बाध्यते, न बाधां जनयति इत्यर्थः। अर्थात् तस्य सा तज्ज्ञानं न बाधितं भवति इति। तत्र किमस्ति? तद् प्रत्यक्षमेव अस्ति। तेन कारणेन तान् भावान् आर्षेण चक्षुषा ऋषयः पश्यन्ति, तद् दृष्ट्वा ते किमपि वदन्ति। तेषां वचनं, तेषां वचनं, किं वचनं? तेषां किमपि वाक्यं प्रमाणं ते यत् कथयन्ति तत् अनुमानेन न बाध्यते। अनुमानप्रमाणेन तेषां ऋषीणाम् आर्षज्ञानपूर्वकम् आर्षज्ञानं तस्य बाधा न भवति।
इति एतस्याः कारिकायाः आशयः। पुनरेकवारम् अन्वयं पश्यामः। अतीन्द्रियान् अत एव असंवेद्यान् भावान् ये इत्यस्य अर्थः ये ऋषयः आर्षेण चक्षुषा पश्यन्ति तेषां ऋषीणां तथा भूतम् इति करणीयं योजनीयं। तथा भूतं वचनम् अनुमानेन न बाध्यते। इत्यर्थः। अनुमानप्रमाणेन तस्य बाधा न भवति इत्याशयः। इति श्लोकः। इदानीं पठामः एकवारम्। अतीन्द्रियानसंवेद्यान् अतीन्द्रियान् पश्यन्त्यार्षेण चक्षुषा पश्यन्त्यार्षेण चक्षुषा ये भावान् वचनं तेषां नानुमानेन बाध्यते। नानुमानेन बाध्यते।